भोगण्डम् वारणाण्डम् परवरविरटम् डम्पडम् पौरुडम्बम् डम् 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 डिडिम्बम् धामपि धामै झम्प झम्पैश्च झम्पै तुल्यास्तु तुल्या धुम धुम धुमकै कुङ्कुमाङ्कैः कुमाङ्कैः एतत्ते पुण्ययुक्तमहरः करः पातु माम् नारसिंहः भोगण्डम् वारणाण्डम् परवरविरटम् डम्पडम् पौरुडम्बम् डम् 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 डिडिम्बम् धामपि धामै झम्प झम्पैश्च झम्पै तुल्यास्तु तुल्या धुम धुम धुमकै कुङ्कुमाङ्कैः कुमाङ्कैः एतत्ते पुण्ययुक्तमहरः करः पातु माम् नारसिंहः पातु माम् नारसिंहः रं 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 रक्तवर्णम् दिनकरवदनम् तीक्ष्णम् साकरालम् रं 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 रम्यतेजम् गिरिचलनकरम् कीर्ति पञ्चाधिवक्त्रम् रं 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 राजयोगम् सकलसुमनिधिम् सप्तभेतालभेद्यम् रं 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 राक्षसान्तम् सकलदिशयशम् रामदूतम् नमामि रं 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 रक्तवर्णम् दिनकरवदनम् तीक्ष्णम् साकरालम् रं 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 रम्यतेजम् गिरिचलनकरम् कीर्ति पञ्चाधिवक्त्रम् रं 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 राजयोगम् सकलसुमनिधिम् सप्तभेतालभेद्यम् रं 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 राक्षसान्तम् सकलदिशयशम्